अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य भूतकौशिक ऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद्हनुमानकीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः। ध्यानं ध्यायेदाजानुबाहुं बद्धपद्मासनस्थं पीतं वासवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारोडसितामुखकमलमिल्लोचनं निर्दामं नानालङ्कारदीप्तं दशतमरुजटामण्डलं रामचन्द्रम्। स्तोत्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं कोशं महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं शासितुर्धनुर्बाण पाणिनक्तचरान्तकं स्वलीलया जगत्त्रातु माविर्भूतमजं विभुं रामरक्षा पठेत् प्राज्ञः पापग्नि सर्वकामदां शिरो मे राघवः पातु पालं दशरथात्मजः कौसल्येयो दशो पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्दो दिव्ययुधः पातु कुजो भग्नेशकामुकः करो सीतापतिः पातु हृदयजामदग्न्यजित् मध्यं पातु करध्वंसी नाभिजाम्बवदाश्रयः सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः गुरुरघुत्तमः पातु रक्षः कुलविनाशकृतः चानुनिषेतुकृत् पातु शङ्के दशमुखान्तकः पादो विभीषणश्रिदः पातु रामोऽखिलमवपुः एता रामबलोत्पेतां रक्षां यः सकृति पठेत् स चिरायुः सुखी पुत्रो विजयी विनयी भवेत्। पातालभूतलव्योम चारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापे मुक्तिं च विन्दति। जगज्जयत्रिकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेतस्य करष्टाः सर्वसिद्धयः वज्रपञ्जरनामेकं यो रामकवचं स्मरेत् अव्याहताख्यः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः करुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरो फलमूलाशिनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षः कुलनिहन्तारो त्रायेतां नरपुत्तमो आतसज्जधनुषा विशुस्पृशा वक्षयाशो निषङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणावग्रतः पति सदैव गच्छताम् सन्नद्धः कवची कङ्गी जावबाणधरो युवा गच्छं मनोरथोऽस्माकं रामः पातु सलक्षणं रामो दाशरथिः शूरो
लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयोर्गोत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जगन्नित्यं मद्भक्तः श्रद्धान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षमपीतवाससं स्तुवन्ति नाम वीर्दिव्ये न ते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणाणवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिमम् रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृह्णामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता राममत्पिता रामचन्द्रः स्वामी राममत्सखा रामचन्द्रः सर्वस्वमे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयुतमुख्यं श्रीरामदूतं शरणं प्रपद्ये कुञ्जतं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानां भर्जनं सुखसम्पदां सर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे वो राम मामोत्तर राम रामेति रामेति रमे
रामे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने। इति श्रीबुद्धकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्। श्रीसीतारामचन्द्रार्पणमस्तु।